शुभतिथौ भृगुवासरे शुभवासरे पुनर्वसु नक्षत्रे शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ अस्य श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य आदिमध्यान्तर्हितस्य अगणितानेक दिव्यावतारस्य देवोत्तमस्य जगत्कुटुम्बिनः जगद्रक्षणार्थं लीलया अवतीर्णस्य भद्राचल सीता लक्ष्मण समेत श्रीरामचंद्र स्वामिनः कैंकर्य रूपं श्रीमद्वेदमार्ग प्रतिष्ठापनाचार्याणाम् उभय वेदांताचार्य पीठाधिपतीनां जगदाचार्याणां श्री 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 त्रिदंडी श्रीमन्नारायण रामानुजजीयर स्वामी श्रीचरणानां मंगलाशासन पुरस्सरं लोक कल्याणार्थं राजराष्ट्राभिवृद्ध्यर्थं क्षेत्राभिवृद्ध्यर्थं सकल संपत्समुद्ध्यर्थं समस्त मंगलावाप्त्यर्थं श्री सीता लक्ष्मण समेत श्रीमदखिलाण्डकोटि ब्रह्माण्डनायकस्य देवदेवोत्तमस्य भद्राचल सीता लक्ष्मण समेत श्रीरामचंद्र स्वामिनः संवत्सर प्रयुक्त वसंत पक्ष नवाह्निकध्वजारोहण तिरुकल्याण महोत्सवाख्ये कर्मणि आह्निक तृतीय दिवसे श्रीरामचंद्र श्रीरामनवमी दिव्य कल्याण महोत्सवं करिष्ये। अंता ఒకసారి చెప్పండి. शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्व शान्तये यस्यद्विरदा वक्त्राद्याः पारिषद्याः परशतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये श्री भगवदाज्ञया भगवत्कैंकर्य रूपं మీ అందరూ కూడా మీ గోత్రం చెప్పుకోండి. అంతా కూడా గోత్రస్య నామధేయస్య సకుటుంబస్య సపరివారస్య క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయుః ఆరోగ్య अभिवृद्ध्यर्थं धर्मार्थ काममोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं आध्यात्मिक आधिदैविक आधिभौतिक तापत्रय उपशान्त्यर्थं श्रीभद्राचल श्रीरामचंद्र स्वामिनः कटाक्षद्वारा सर्वाभीष्ट सिद्ध्यर्थं श्रीरामनवमी तिरुकल्याणोत्सवं आचार्य श्रीहस्तेन करिष्ये। अस्मिन् भारतदेशे वर्तमानानां सनातनधर्म अवलम्बीनां सर्वासां प्रजानां सर्वेषां प्राणिनां च अस्मिन् भारतदेशे विद्यमानानां वैदिकानां पालकानां कर्षकानां कार्मिकानां च आयुरारोग्य ऐश्वर्याभिबल सिद्ध्यर्थं